यद्वत् कालक्रमः न भवति तथैव देशक्रमः अपि न भवति। अत एव देशक्रमोऽपि अत्र नास्ति इत्याह। अत्र इति पदेन किमभिप्रेतं? कुलयागः। कुलयागेऽपि कुलेश्वर्याः तर्पणे देशक्रमः यथा न कालक्रमः यथा नास्ति तद्वद् देशक्रमः अपि नास्ति। अत्र क्रमे भेदतरोः समूलमुन्मूलन उन्मूलनाद् आसनपक्षचर्चा पृथक् न युक्ता परमेश्वरो हि स्वशक्तिधाम्नीव विशंश्रमीति। अत्र आसन इत्यादि यदि देशक्रमः नास्ति तर्हि आसनादिप्रदानं कस्मिंश्चित् देश एव तु भवितव्यम्। दिव्ये यत् आसनम् ईदृशम् आसनं परिकल्पयामि यद्वा आवाहनं स्थापनं संस्थापनं सन्निरोधनम् इत्यादिकं तत्सर्वं देशसापेक्षं भवति। तो आसनं मदत्वा अर्चना न भवति। आसनं तु कस्मिंश्चित् देशविशेषे कल्पनीयम्। यदि देशक्रमः नास्ति तर्हि आसनस्य किं भविष्यति? अत्र क्रमे भेदतरोः समूलमुन्मूलनात्। यतो हि भेदरूपी तरुः भेदस्य यत् प्रसक्तानुप्रसक्तिः यद् वर्तते भेदस्य शाखा प्रशाखान्यायेन भेदप्रथायाः अस्मिन् क्रमे भेदरूपी वृक्षस्य समूलम् उन्मूलनं मुख्यं वर्तते। तो अतएव आसन पक्ष चर्चा आसन इत्यादि चर्चा पृथक न युक्ता परमेश्वरो हि शक्ति स्वशक्ति धामनी विशंश्रमीति। तो आसनस्य पक्ष आसनादि समर्पणं कश्चित् देश विशेषे भवति तदत्र न मीमांसितं पृथक न युक्तं यतो हि परमेश्वरः स्वशक्ति धामनी विश्रंशमीति। अनुत्तर दृशा तस्य आसनादि कल्पना न भविष्यति। परापूर्जायां सर्वाधारस्य चासनं पूर्णस्य आवाहनं कुत्र? सर्वाधारस्य चासनं। सर्वाधारस्य आसनं न क्वापि भवितव्यम्। अतो हि स्वशक्ति स्वमहिमिनी एव परमेश्वर विशंश्रमीति तत्र सुखम् आसीनः। अतएव पृथक् क्वचित् आसनस्य कल्पना अत्र नास्ति। शक्तयो स जगत्कृष्णम् इत्यादियुक्त्या हि सर्वं स एवेति को नाम तदतिरिक्तो देशोऽस्ति योऽपि अस्य आसनतां गच्छेत। अत्र कुलक्रमः मीमांस्यते। अस्य कोऽपि ये मन्ये कुलक्रमेषु पंचविधेषु षड्विधेषु कुलक्रमेषु यत् संविधि यत् अर्चना क्रियते तस्य इदानीं तंत्रसारे यत् संविधि षष्ठः कुलपर्वः कुल स्थानम् अर्चनायाः आधारः षष्ठः यत् प्रोक्तं तत्र तस्य तं व्यपेक्ष्य अत्र मीमांस्यते। एवं अर्चा विधिम् अविधाय तत्संगतम् एव जपस्वरूपं निर्णयति। तो एतावता तत्र आदेश काल उभयथा देश परिच्छेदः नास्ति काल परिच्छेदः नास्ति। अतएव देश काल परिच्छेदाभावात् तत्र तिथि वारादि कल्पना तत्र नास्ति। कस्मिन् देशे कस्मिन् पुण्य पर्वसु एव पूजनं करणीयम् इति तत्र नास्ति नियमः। और काल देशाभावात् देश सर्वत्र व्यापकत्वात् आसनम् अत्र पृथक् न मीमांसितं। स्वशक्ति धामनि एव परमेश्वरः विशंश्रमीति तत्र तमेव अधिष्ठाय वर्तते। एवं अर्चा विधिम् अविधाय तत्संगतम् एव जपस्वरूपं निर्णयति। जपः इदानीं जपस्य का गतिः स्यात्? यदि आसनं नास्ति देश परिच्छेदः नास्ति काल परिच्छेदः नास्ति ततो जप प्रकर्तव्यस्त्रिलक्षादि विभेदतः उक्तं श्री योग संचारे सच चित्रस्वरूपकः। त्रिलक्षादि विभेदतः यत् जपः प्रकर्तव्य तंत्रसारे प्रायश्चित्त इत्यादौ एकावृत्तिम् आरभ्य लक्षत्रय पर्यन्तं मालिनी इत्यादि मंत्राणां परा प्रभृति मंत्राणां वा जपः विहितम्। तो त्रिलक्षादि विभेदतः जपः कर्तव्यः। तो तत् जप विषये योग संचार इति नामधेयः ग्रन्थः तंत्रशास्त्रं वा तत्र प्रमाणीक्रियते। सच चित्रस्वरूपकः स जपः चित्रस्वरूपकः। अत्र ये साधारण ये गुलिकावर्धनं जिह्वाग्रे मंत्रचिन्तनम् इत्यादिवत् मंत्रस्य आम्रेडनं तत्र जपः न भवति। तो चित्रस्वरूपत्वं किम्?
उदये संगमे शान्तौ त्रिलक्षो जप उच्यते। त्रिलक्षः नाम अक्षरसङ्ख्या नास्ति। यदा कश्चित् ऐङ्ग्रीं ग्रीं त्रितारी इत्यादीनां लक्षत्रयम् इति परिमितं जपः नास्ति। लक्षत्रयं नाम लक्षत्रयी, तत्र लक्ष लक्ष्य यकार इत्यस्य अविनाभाव अनयोः अभेद इति रीत्या अस्य चिन्तनं कृतं, प्रयोगः क्रियते। उदये प्रथमः लक्षः उदये, यत्र यथा उदयति नादः, नाद इत्यादिकं, यतः संगच्छति, अत्र हकार सकारयोः यत्र संगतिर्भवति, और शान्तः यत्र च शान्तिः भवति, यत्र प्रविलीयते, एवम् अस्य लक्षः त्रिलक्षः। ततो जपः प्रकर्तव्यस्त्रिलक्षादिविभेदतः। त्रिलक्षभेदः एवं भवति। लक्षं लक्षं संख्यावाचकम् अत्र न स्वीकृतं, किन्तु लक्षं मित्रे लक्ष्यं, लक्ष्यं लक्ष्ये शय प्रत्ययः भवति ण्यत् वा? लक्षम् अर्हति इति लक्ष्यं। त्रिलक्षो जप उच्यते। आस्ये गमागमे सूत्रे हंसाख्ये शैवयुगमे। आस्ये मुखे गमागमे मुखे उदयः, गमागमे यत्र तस्य गमनं भवति श्वास प्रश्वास रीत्या तत्र भवति संगमः। हंसाख्यः यत्र शान्ते शैवयुगमके। अच्छा, ये त्रिलक्षादि विभेदक, अत्र त्रिलक्ष इति प्रोक्तम्। पंचलक्षाः सन्ति। आस्ये एकः, गमागमे द्वितीयः, सूत्रे तृतीयः, शैवयुगमे हंसे चतुर्थः, शैवयुगमे शिवयोः संघट्टे पंचमः। एवं पंचलक्षाः सन्ति। तो द्विविधा जपः त्रिलक्षः उदय संगम शांति इति। हास्य मुखे गमागमे सूत्रे हंसे और शैवे एवं पंचलक्षाः सन्ति। पंचलक्षा इमे प्रोक्ता दशांशं होममाचरेत्। अस्य दशमः अंशः यावत् जप संख्या तस्य होमः क्रियते। तो लक्ष पंचलक्षाः इत्यस्य दशांशं होममाचरेत् इति अग्रे वक्ष्यति। होमः किं? नेत्रे गमागमे वक्त्रे हंसे चैवाक्षसूत्रगे शिवकृष्णसमायोगे षड्लक्षो जप उच्यते। त्रिलक्ष आदि इत्यनेन त्रिलक्षः, पंचलक्षः, षड्लक्षः इत्यादिवत् रुद्र 11 लक्ष पर्यन्तं जपस्य संख्या अत्र प्रोक्तम्। पंचलक्षाः प्रोक्ताः नेत्रे गमागमे वक्त्रे हंसे अक्षसूत्रे मालिका यद्वा अकारादिक्षकारान्त यत् मातृकावर्णानि सन् मातृकावर्णानां शिवशक्ति समायोगे शिवयोः संघट्टे षड्लक्ष जप उच्यते। एवं पंचविधाः अस्य त्रिलक्षं, षड्लक्षं, पंचलक्षं, षड्लक्षं। नेत्रे गमागमे कर्णे हंसे वक्त्रे च भामिनी हस्ते युग्मके चैव। तत्र मन्ये अक्षसूत्रके यद् मालिका गुलिकावर्तनं यया क्रियते अक्षसूत्रं, तत्रापि एकस्थानं लक्ष इति पर्यायत्वेन लक्ष इति एभ्यः महेश्वराभिनवगुप्तेन स्वीकृतम्। ये स्वयं न प्रोक्तं, किन्तु योगसञ्चारशास्त्रे यत् प्रोक्तं तमनुसृत्य अत्र व्याख्यातम् अस्ति। हस्ते च युग्मके चैव। पंचलक्षेषु हस्तयोः हस्तयुगलम् आहत्य सप्तविधः भवति। नेत्रे गमागमे कर्णाौ वास्यं गुह्यं च गुह्यकम्। नेत्रे गमागमे श्वासप्रश्वासयोः कर्णाौ आस्यं गुह्यं गुह्यकं। शतारेषु शतारः मध्यस्थं सहस्रारेषु भामिनी। शतारे सहस्रारेषु जप एष रुद्रलक्षो होमोऽपि अत्र दशांशतः दशलक्ष जपः क्रियते। येषु स्थानेषु होमः अप्यत्र मन्ये चिदग्नौ एव हूयते। पुरा यत् प्रोक्तं तद्वत् एव होमः भवति। बाह्ये स्थण्डिलादौ अग्न्यादौ आहितायाम् अत्र होमादि वेद्यां होमः न विधीयते।
जप एव रुद्रलक्षो होमोऽप्यत्र दशांशतः। नेत्रे गमागमे कर्णे मुखं ब्रह्मबिलान्तरं, नेत्रे गमागमे कर्णौ मुखं ब्रह्मबिलान्तरं, ब्रह्मरन्ध्रे स्तनौ हस्तौ च पादौ च गुह्यचक्रे द्विरभ्यसेत्। यत्र यत्र गतं चक्षुर तत्र तत्र गतं मनः, हंसस्तत्र द्विरभ्यस्यो विकासा अंकुच विकासा कुंचनात्मकः। यत्र चक्षुषां प्रसारः भवति तत्र तत्र मनसः, यतोहि मनादिभिः अंतःकरण संस्कृता वृत्तिरेव चक्षुरादिद्वारेण निर्गत्य वस्तून् व्याप्नोति। यत्र चक्षुर्गच्छति तत्र तत्र मनश्च गच्छति। हंसस्तत्र द्विरभ्यस्यो, ततः हंस इत्यनेन हकारेण बहिर्याति, सकारेण आविशेत् पुनः। तो हंसेन चक्षुरादि द्वारा बहिर्निर्गत्या वृत्तिः दृश्यान् व्याप्नोति। प्रथमः तत्र भवति प्रथमा विकासः, द्वितीयः आकुञ्चनम्। आकुञ्चनं ततः आहृत्य प्रत्याहृत्य स्व विश्रांति स्थाने तस्य नियोजनम् आकुञ्चनात्मकम्। एतदधिगमाय एव च षोडशलक्षो जपः कार्यः इत्येवमादि उक्तम्। तत् यत्तु लक्षाणां यथं न्यूनत्वम् उक्तं, ये लक्ष्य इति संख्यापर्यायत्वेन न स्वीक्रियते आगमिकैः। यत्तु लक्षाणां यथं न्यूनत्वम् उक्तं, तत्र योगिनाम् तारतम्यं निमित्तं। योगीषु ये निष्ठिततराः सन्ति तेभ्यः त्रिलक्षम् एव करणीयम्। अनुसंधान तारतम्येन योगिभिः यत् अनुसंधानं क्रियते तस्य तारतम्येन ये बहिर्मुखाः सन्ति तेषां कृते 11 लक्षम्। ये ततोपि ये समाहिततराः सन्ति तेषां कृते कति रुद्रलक्ष 11 लक्षः। ये अन्यथा सप्तलक्षः सहस्रार रुद्रलक्षः सप्तविधः सप्तलक्षः, अन्येषां कृते 5 लक्षः। ये अतीव योग्यतराः अर्थात ये अनुसंधाने निपुणाः सन्ति तेषां कृते लक्षत्रयम् एव तावत् जपः विधीयते। एवं आसनस्य और देशकालादीनां पारमार्थिकं रहस्यं उक्त्वा कुलयागे संवितयागे वा अस्य पर्यायः षष्ठः संवितयागः अपि अस्य पर्यायः। एवं अपमार्ग निरोधात् मध्यधामनि एव प्ररोहं प्राणः अपमार्गः अवांछितः सव्यापसव्य मार्गयोः अपमार्ग इति नाम। यथा वैदिकाः एकया यात्यनावृत्तिम् अन्यया आवर्तते पुनः, तो अनयोः रक्त शुक्ल कृष्ण गति येते जगतः शाश्वती मते। तो एभ्यः विलक्षणः एकः मध्यमार्गः भवति। तस्य निरोधात् अर्थात् तस्मिन् प्रवेशात् मध्यधामनि एव प्ररोहं प्राप्तः प्राणः संविदरूपस्य उद्रेकात् विश्वात्मकताम् एव अयायात् गच्छेत गच्छति इति ये किं लडर्थे लोट। तदाह स आत्मा मातृका देवी शिवो देह व्यवस्थितः अन्यः सोऽन्योऽहमित्येवं विकल्पं नाचरेद्यतः। मातृका देव्याः प्रथमः अक्षरः किं भवति अकारः, अंतिमः किं भवति मकारः, मध्ये च हकारः। एवं अहमर्थः एव आत्मा, स आत्मा मातृका देवी शिवो देह व्यवस्थितः। मातृका आत्मा एव अहमर्थ रूपः शिवः, स देहे स्वशरीर एव व्यवस्थितः। अन्यः सो अन्योऽहमित्येवं विकल्पं नाचरेद्यतः। यतः अर्थात यतो हि यस्मात् कारणात् यतो हि ईदृशं विकल्पं पार्थक्येन अन्यः शिवः अहं शिवात् भिन्नः इत्याकारकः विकल्पः न आचरेत् अर्थात अस्य आचरणं न कुर्यात्, तादृशं विकल्पं न स्वीकुर्यात्। शिवात्मैक शिवाद्वय भावे निष्ठितः स्यादित्यस्य एतावता अस्य अर्थः। मातृका देवी पारमेश्वरी शक्ति, शिवश्च नरशिवात्मकतया स एव परिस्फुरेत् इत्यर्थः।
अत एव मंत्रस्य प्राप्त तदैकात्मिकस्य प्राणस्य आत्मनश्च मंत्रयितुर् न कंचिदपि भेदम् अनुसंदध्यात् इत्याह। तो मातृकाः एकात्म्यस्य प्राणस्य आत्मनश्च मंत्रयितुः न कंच मंत्रयितुः आत्मा प्राणः और परमेश मंत्रः एभ्यः यत् षड्विध ऐक्यं भवति साधारणे तदत्र एवं विधा भवति। तदैकात्म्यस्य प्राणस्य आत्मनश्च मंत्रयितुः न कथंचित् न कंचिदपि भेदम् अनुसंदध्यात् इत्याह। अन्यो अहमित्येवं विकल्पं नाचरेद्यतः यो विकल्पयते तस्य यतः यो विकल्पयते तस्य सिद्धिमुक्ति सुदूरतः। अन्यत्रापि प्रोक्तम् आदिमान्त्य विहीनास्ते मंत्रा स्युः शरदभ्रवत्। अहमर्थ ज्ञानम अहमर्थस्य वृत्तिविज्ञानं विना मंत्रादि किं कार्यक्षमाः न भवन्ति। तस्य सिद्धिरपि दूरतः मुक्तिरपि दूरतः। अथ षोडशलक्षादि प्राणचारे पुरोक्तवत् एवं सम आहत्य षोडशलक्ष इत्यादिवत् प्राणचारे या षोडशलक्ष बुद्धि क्रियते तद्वत् शुद्धाशुद्ध विकल्पानां त्याग एकांत उच्यते। इदानीं प्रोक्तम् आसनादिकल्पना देशकालादि परिच्छिन्नं किन्तु एवं विध जपः क्व उपविश्य क्रियते एकान्ते विजने मठिकादौ वा क्व उपविश्य एवं विधा जपः क्रियते तो कथ्यते एकांत स्थानं किम् एकांत स्थानं भवति यत्र शुद्ध अशुद्ध विकल्पानां त्यागः क्रियते। एकांते रहसि उपविश्य जपः क्रियते तो एकांतः क्व भवति एकांता मठे विजने और वनादिषु न भवति। विक्षुद्ध विकल्पानाम् अशुद्ध विकल्पानां च परित्याग एव एकांत उच्यते। द्वैत प्रथा भवति और तत् किं बहु प्रसरः द्वैतात्मकः प्रसरः यत् भवति तत्रैव अनेकान्तत्वं भवति। तो अनेकान्तत्व प्रहाणम् एव तावत् एकान्तः एकान्तस्थानं तत्रस्थः स्वयमेव एष जुहोति च जपति अपि। तो तत्र स्वयं यथा आचमन मंत्रे उच्यते अहमेव आत्मानं जुहोमि स्वाहा। आर्द्रं ज्वलति ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेव अहम् आत्मानम् अहमेव स्वयं आत्मा अहमेव अहम् आत्मानं जुहोमि स्वाहा। तदत्र प्रोक्तं तत्रस्थ स्वयमेव एष जुहोति च जपत्यपि। तत्र स्वयं एव शिवः स्वयं स्वात्मानं जपति स्वयं च जुहोति। स्वसंकल्प विकल्पानाम् आत्मनि प्रहाणम् आत्मनि प्रविलापनम् एव जपः। जपः संजल्प वृत्तिश्च नादामर्ष स्वरूपिणी तदा मृष्टस्य चिदभग्नौ लयो होम प्रकीर्तितः। जपः किं संजल्प वृत्तिश्च संजल्प वृत्तिः यत्र मन्ये स्तोत्र पाठादिपेक्षया जपः भवति संजल्प वृत्तिः। तस्य जपोजल्पः शिल्पं यत् प्रोक्तं तत् जपः यत्किमपि वचोभिः मध्यमायां यत्किमपि चिन्त्यते यत्किमपि परिभाव्यते पश्यन्त्यां मध्यमायां वैखर्यां वा तत्सर्वं जपः। पुनः नादामर्ष स्वरूपिणी नादात्मनः विमर्शः यः भवति परादीन् वैखर्यादीन् वैखर्याः मध्यमायाः पश्यन्त्याः विद्यात्मनि नादात्मने विमर्शस्वरूपिणी नादे यः प्रविलापनं भवति तस्य नाम भवति जपः। होमः किं तदा मृष्टस्य चिदबन्नो एवं यत् यः विमर्शः भवति आत्मविमर्शे एवं यत् नादान्तरवर्ती यत् किमपि वर्तते शाब्दी ब्राह्मी वा सृष्टिः तत्सर्वं चेदग्नौ तस्य लयः होमः इति प्रकीर्तितः तस्य होम इति नामधेयः। आमर्षश्च पुरा प्रोक्तः यद् आमर्षस्वरूपिणी आमृष्टस्य चिद्वग्नो लयो होमः तत् अमर्षः किम् आमर्षः किं विमर्शः किम् आमर्षश्च पुरा प्रोक्तो देवी द्वादशकात्मकः द्वे अन्त्ये संविदौ च लय रूपाहुति कृताः। ये पुरा ये द्विचक्रः यत् प्रोक्तम् अस्य विमर्श आमर्ष इत्यस्य पुरा एकवारं वर्णनम् आगतः तमेव पुरा यत् प्रोक्तं तस्यैव अत्र अनुवादः क्रियते।
देवी द्वादशकात्मकः द्वादश दिव्यः यद्वा कर्णचक्रेश्वर्यः मन बुद्धि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि आहत्य द्वादश चक्रात्मकः यः यद्भवति द्वादशकात्मकः द्वे अन्ते संविदि तदनन्तरं संवित् वर्णौ यद्वा संविदि तत्र लयरूप आहुति क्रियाः तत्र विषयेन्द्रिय संचाराणां तद इंद्रियादौ इंद्रियाणां मनसि मनसः बुद्धौ और सर्वान् आहत्य संविदे अर्थात चिदात्मनि चिदग्नौ तस्य प्रविलापनं तस्य होमः तत् लयः आहुति इति नामधेया भवति। दशान्यास्तदुपायाय तदुपायाय इत्येवं होमे दशांशताम् यदि पुरा यत् प्रोक्तं दशांश होमः प्रायशः क्रियते जपः होमः तर्पणं ब्राह्मण भोजनम् इत्यादिकं यद् भवति तत्र दशांशं दशांशं कृत्वा साधारणासु उपासना पद्धतिषु यद् भवति तत् अत्र तस्यैव पारमार्थिकं रहस्यं दशांश होमः किं भवति तत् प्रोक्तम्। दशान्यास्तदुपायाय इत्येवं होमे दशांशताम् तो दशान्य दश अन्य अर्थात द्वादश शक्तयः सन्ति अन्येषां दश इति कर्णेन्द्रियाणां होमस्य दशांशतायाम् अयम् अभिप्रायः। दशांशता दशान्याः तदुपायाय इत्येवं होमे तदांशताम् तदा दशांशताम् शंभुनाथ आदिक्ष श्री शंभुनाथ आदिक्ष त्रिकार्थाम्बोधि चंद्रमा त्रिक अम्बोधि त्रिक शास्त्रस्य महासमुद्रस्य चंद्रमा रूपः श्री शंभुनाथः एवं आदिशति स्म यत् दशांश होमः यत् साधारणतया प्रोच्यते तस्य को अर्थः एत होमस्य द्वे अन्त्ये संविदाौ इति परप्रमात्र स्वातंत्र शक्ति रूपे अत्र द्वादशक मध्यगात् द्वादशं द्वादश इति प्रोक्तं द्वादश देवी द्वादशात्मकः तेषु दशान्यः यद्भवति दश व्यतिरिक्ता परप्रमात्र स्वातंत्र शक्ति रूपे ये द्वे अवशिष्टे तेषु एते एव अस्मद्दर्शने स्वतंत्रो बोध परमार्थः इत्यादि युक्त्या परप्रमात्र स्वातंत्र शक्ति इत्यादि द्वयोः अंतस्थानीये द्वे इत्यादि युक्त्या विश्रांति स्थानम् इत्येवम् उक्तं तदुपायाय इति मेयमानादि सोपानक्रमेण मेयमानादिसोपान मेयं माने मानं च परप्रमातरी परप्रमाता च स्वतंत्र शक्ति रूपे अस्मिन् प्रविलापनेन विश्रान्तेरुक्तत्वात् एतत् च शाक्तोपाय आहनिक एव विभज्य उक्तम्। शाक्तोपाय कश्चित् अस्मिन् आहनिकं भवति तस्मिन् विविच्य अस्य विस्तारः तत्र भवति तत एव अवधार्यम्। एवमत्र होमस्य दशांशतायाः अयम् अभिप्रायः यतस्मत् गुरवः। स्पष्टं जातम्? अच्छा इति दिवाकर जी न सन्ति वा? जी जी स्वामी चरण अस्मि। दशांश इत्यस्य दशांश अर्थात द्वादश संवित देवी द्वादशके यत् अतिरिक्ताः द्वे शक्तिः अर्थात द्वे शक्तिः नाम परप्रमात्र शक्तिः स्वातंत्र शक्तिः तो दशान्य अस्यैव दशान्य इति अस्य उपायाय इति यः होमः भवति तस्यैव दशांशताम् इति दशांश होमः इति अस्य पारमार्थिकं रहस्यं वर्तते इति श्री शंभुनाथः अस्मै माहेश्वराभिनवगुप्ताय एवं आदिष्टवान्। यद् जपः क्रियते लक्ष्य परिमितं जपः तस्य दशांशः 1000 दशसहस्रं वा तस्य दशांश होमः तदत्र न करणीयं भवति तस्य अत्र आवश्यकता नास्ति। तत्रापि लक्ष्य संख्या इत्यस्यापि 3 लक्ष 5 लक्ष 7 लक्ष रुद्रलक्ष इत्यादि रीत्या अस्य पारमार्थिकम् एव तावत् लक्षादिपदानां पारमार्थिकं रहस्यम् एव आसादनीयं कुलयागे अंतर्यागे संविधियागे व संविधौ संविधि यत् यः कुलयागः क्रियते तस्य एवं विधः क्रमः।
एवं जपहोम पर्यन्तम् अर्चाविधिम् अभिधाय दौतं दौतं विधिम् अभिधातुम् उपक्रमति। जपः होमः दशांश जपः होमः तर्पणम् एवति जपो होमस्तर्पणं च मार्जनं विप्रभोजनं दीपदानम् इति पञ्चाङ्ग उपासना षडङ्ग उपासना वा भवति। तो तत्र एकैकं कृत्वा एतेषां पारमार्थिकं रहस्यम् उक्त्वा दौतं विधिम् अभिधातुम् उपक्रमति। दौतविधिर्भवति दूतीयागः। साकं बाह्यस्तथा तया शक्त्या यदा त्वेष समर्चयेत तदायं परमेशोक्तो रहस्यो भण्यते विधिः। नित्योदिता परा शक्तिर्यद्यप्येषा तथापि तु बाह्यर्चा विहीनस्य दुष्प्रापः कौलिको विधि। यदि बाह्यर्चा न कुर्यात् एवं यदि कथ्यते बाह्यर्चायाः तत्र बाह्यर्चा किमर्थं करणीयं यदि एवमेव पुरस्चरणं भवति एवमेव जपः तर्पणं भवति एवमेव तस्य पारमार्थिकम् आसनं होमः दशांश होमादिकं यदि केवलम् आत्मचिन्तनेनैव भवति शिवात्मभावेनैव भवति तर्हि बाह्यार्चनं कथं कुर्यात्। तो ये कथ्यते तावदवश्यं भाव्यं साकं बाह्यस्थया शक्त्या यदा त्वेष समर्चयेत् तदायं परमेशोक्तो रहस्यो भण्यते विधिः। अस्य पारमार्थिकं रहस्यम् एतावता यद् कृतं तत् कस्मै उच्यते येन कुलयागः द्वितीयागः कृतं स्यात्। सर्वेषां येन एकान्ततः कदानीं किमपि न कृतं तस्मै यदि सहसा एवं ब्रूयात् कि सर्वाधारस्य क्वापि आसनं नास्ति यतो हि देशपरिच्छेदः नास्ति और पूर्णस्य आवाहनं न भवति यतो हि परमात्मा परिपूर्णः तो तेन वराकेण येन कदानीमपि इष्टदेवता न तु आहूतः न तु स्थापितः न तु पूजितः न तु तर्पितः तस्य बाह्यं जपः न कृतं होमः न कृतं तस्मै अस्य किं प्रयोजनं। कृते सति एव इदानीम् अस्य पारमार्थिकं रहस्यं विज्ञाय शिवात्मैक्यभावं विमृष्टव्यं त्वया इति इदानीं गुरुणा उपदिश्यते तदानीं तस्मै एवं विधाः रहस्यो भण्यते विधि। कस्मै भण्यते अयं परमेशोक्तो विधिः कस्मै भण्यते साकं बाह्यस्थया शक्त्या यदा त्वेष समर्चयेत्। कुलयागे यद्वा शक्ति वाममार्गे शक्त्या सह उपविश्य श्रीचक्रार्चनं यद्वा यस्य यद् अधिदेवता यस्य यः कश्चित् अपि देवता स्यात् तस्य अर्चना पूजनं क्रियते। तो बाह्यस्थया शक्त्या यदा त्वेषः समर्चयेत समर्चना यदि क्रियेत तदायं परमेशेन ये रहस्यः भण्यते। परमेश्वरेण यदुक्तं तदानीम् अस्य इदं रहस्यं तस्मै ज्ञाप्यते। नित्योदिता पराशक्तिर्यद्यप्येषा तथापि सा पराशक्ति नित्योदिता प्रोक्तं केन महेश्वर किं नामधेयः महेश्वरानन्दनाथे विश्वपते ताम्बूलासव विश्वाहंकृति पुष्पैः या पूजा सा पूजा मता सुलभानि विश्वपते। तत्र यद्यपि नित्योदिता तथापि बाह्यर्चा विहीनस्य दुष्प्रापः कौलिको विधिः। ये कौलिको विधि पुरा यत् प्रोक्तं कुलयागः सर्वादे अस्य आहनिकस्य आरंभे कौलिको विधिः कौलिकी विधिः इत्यनेन किम् अभिप्रेतं कुलयागः कुलयागः विधीयते यागपर्याय। तत्र परात्रिषितायां कौलिकी विधिः कौलिको विधिः नाम विश्वं विश्वात्मकत्वं सर्वात्मकत्वम् इत्याद्युक्त्या बाह्यचर्यया तदवश्यं भाव्यं तावदवश्यं भाव्यं। तत्रापि च द्वितीयमन्त्रेण काचित् तत्सम्पत्ति इत्याह बाह्यस्थया शक्त्या साकम् इति कर्तव्य। इदानीं प्रथमः आसीत् बहिर्यागः तन्त्रसारः स्मर्यते विस्मृतं वा। जी जी या जी स्वामी जी। बहिर्यागः द्वितीयः आसीत् स्वशरीरे तृतीयः शक्तिशरीरे चतुर्थः संघट्टे यामले। जी द्वितीयागस्य महात्म्यम् अत्र
उच्छ्रियते बहुक्रिया द्वितीय यागस्य अत्र बहुकारः भवति कर्तव्या सर्वतो दूतिहीनो न सिद्धिभाग। यदि लौकिकी सिद्धिरपि अपेक्षते तर्हि दूती इत्यस्य दूतीयागः अवश्यमेव कर्तव्यम्। तथा ब्राह्मणस्य यथा पत्नी तथा तया सह यजेन मुखे एवं दूती कुलाचार्ये ज्ञेया नित्यो दिते कुले। वाममार्गेण शक्त्या सह उपविश्य एव श्रीचक्रार्चनं क्रियते। यद्वा यस्य या काचित् देवता स्यात् तस्यार्चनं क्रियते। तो यथा यज्ञादौ यज्ञ वैदिके यज्ञे ब्राह्मण यजमान पत्नी निरीक्षेत इत्यादिवत् पत्न्या सह उपविश्य होमः क्रियते। पत्न्या सह उपविश्य होमः नाम पत्नी यज्ञे कदा क्व तिष्ठति, वामे दक्षिणे वा? यज्ञे दक्षिणे दक्षिणे तिष्ठति। दक्षिणे तो अभिषेके दक्षभागे तु वामे, दक्षिणे अन्यत्र वामे। दक्षभागे पत्नीम् उपावेश्य सह यजेन मख्ये तद्वत् एवं दूतिः कुलाचार्ये ज्ञेया कुलाचार्ये वा ज्ञेया नित्योदिते कुले। अस्य नित्योदितायाः कुले एवमेव दूतीं विना यागः न भवति। ननु सर्वत्र अविशेषेणैव भगवदाराधकस्य इत्यादि लक्षणम् उक्तं तत् कथमिह बाह्यस्तया शक्त्या सह समर्पयेदित्युक्तम् इत्याशङ्कां परमेश्वर उक्त्या एव निरवकाशयन् अमुष्य विधेः पीठिकाबन्धं करोति। गुरुः शिवपूजा कथं करणीयम्? अदाम्भिको गुरौ भक्तो गुरौ। गुरूणां पुरतः दम्भो अहङ्कारः, गुरूणां पुरतः यः अहङ्कारी भवति तस्य शिवार्चायाम् अधिकारः नास्ति। अदाम्भिको गुरौ भक्तो शिवभक्तः स्यात्, ब्रह्मचारी अष्टविधमैथुनस्य परित्यागी स्यात्, जितेन्द्रियः अवहितकरणेन्द्रिय संचारवान् स्यात्, शिवपूजा परः नित्य यद्दिनम् उपनीतः यद्दिनं वा व्रतं गृहीतं तद्दिनम् आरभ्य प्रत्यहं शिवपूजायां निरतः स्यात्। अप्रमत्तः मौनी वाचां नियमित वाचः नियमित वाक् स्यात्। मध्यमांस पराङ्मुखः मद्यं नाश्नीयात्, मांसं न पिबेत, मांसं न पिन्नात्मेच्छया मपञ्चकमुरी कुर्यात्। परशुराम कल्पसूत्रे भगवतः परशुरामेण निर्दिष्टं नात्मेच्छया यज्ञादि व्यतिरिक्तं यद्वा यावत् गुरुणा न उपदिष्टम् आत्मेच्छया मपञ्चकं नैव उरी कुर्यात्। तो एवं विधाः भगवदाराधकः भवति। तो भवता कथम् उच्यते यत् दूती यागं विना सर्वं निष्फलम्? निरवकाशयन्नमुष्य विधेः पीठिकाबन्धं करोति। अस्य इदानीं किम् उच्यते? उक्तं श्रीयोगसञ्चारे ब्रह्मचर्ये स्थितिं भजेत्। ब्रह्मचर्यं किम्? ब्रह्मैव नाम किं यदाचरणेऽपि स्थितिं भजेत् इत्याशङ्क्याः। आनन्दो ब्रह्म परमं तच्च देहे त्रिधा स्थितम् उपकारिद्वयं तच्च फलमन्यत् तदात्मकम्। ये परब्रह्म आनंद रूपः। आनंदं ब्रह्मणो विद्वान् न विभेति कुतश्चन इतिवत् ब्रह्मणः आनन्दस्वरूपः। अत्र तान्त्रिकानां मते, कौलिकानां मते, वैदिकानां मते ब्रह्मणः आनन्दमय इति आनन्दमयकोशे मयट् प्रत्ययः कस्मिन् अर्थे वर्तते इत्यत्र भेदः वर्तते, मतभेदः वर्तते। वेदान्ति व्यतिरिक्ते वेदान्तिनां मयट् प्रत्ययः अमुख्यार्थे भवति। आनन्दमयस्य अमुख्यत्वम् एव तावत् स्वीक्रियते। किन्तु तद्व्यतिरिक्ताः वैष्णवादयः, द्वैतिनः, आगमिकाः, कौलाश्च ब्रह्मणः आनन्दमयत्वं स्वीकुर्वन्ति। अत्र प्राचुर्ये अर्थे नहीं किन्तु विकारार्थे आनन्दमयट् प्रत्ययः वर्तते। आनन्दो परमं ब्रह्म, परमानन्दः ब्रह्म, ब्रह्ममय, परब्रह्म आनन्दमयः। आनन्दः आनन्दमयः नहीं किन्तु आनन्द एव। उपकारी द्वयं तत्र फलमन्यत् तदात्मकं। तस्य आनन्दस्वरूपे, आनन्दमयस्वरूपे यत्किमपि उपकारी उपकारी द्वयं अर्थात् बाध्य इत्यादि पंचमकारेषु पंचमः
पंचमः मैथुनं भवति, प्रथमः आद्यं मध्यं भवति इत्यादिवत् पंचमम् और आद्यं ये द्वयोः आनन्दस्वरूपस्य ब्रह्मणः किम् अनुभवेव तस्य आनन्दम् आनन्दं याद इति उक्तम् उपकारी फलम् इति अत्र उपकारित्वेन एतेषां स्वीकारः विधीयते आगमिकानां अत अत एव तदात्मकम् इति सर्वशेषत्वेन उक्तम् उपकारिद्वयं तत्र फलम् अन्यत् तदात्मकम् तत्र फलं किं भवति तदात्मकं तादात्म्येन एतेषु आनन्दमयस्य एव किं उक्तं पञ्चदशीकारेण ब्रह्मैव ईश्वरतां व्रजेत् इति छाया समावेशात् ब्रह्मैव ईश्वरतां व्रजेत् आनन्दमयकोशादि अवच्छेदकत्वेन ब्रह्म एव ईश्वरतां व्रजेत् ईश्वरश्च आनन्दमयः तस्य च सर्वत्र भोग्यत्वमेव तावद् वर्तते अत एव तदात्मकत्वम् इति सर्वशेषत्वेन उक्तं तत्शब्देन च अत्र आनन्दपरामर्शः एवमेषां ब्रह्ममयत्वात् एतदनुष्ठाता ब्रह्मचारी इत्युच्यते ब्रह्मचारी इति पदेन ये बद्धकच्छाः और किं ब्रह्मचारी इति पदेन किम् अत्र विपरीतं ये इत्यपि ब्रह्मचारी इति पदेन ब्रह्मणि वेदे कर्तुं शीलम् अस्येति ब्रह्मचारी ब्रह्मणि वेदे वेदाध्ययनार्थं यत् व्रतं गृह्यते मेखला गुरुकुलवासादि नियमोपेतः यद्वेदाध्ययनं क्रियते तद्वान् ब्रह्मचारी भटो वा इति उच्यते द्वितीयः ब्रह्मचारी ब्रह्मणि प्रत्यगात्मनि यः चरति अर्थात् तस्मिन् निष्ठितः भवति तस्य ब्रह्मचारी इति संज्ञा भवति अत्र ब्रह्मचारी इति पदेश ब्रह्ममयत्वाद् एतदनुष्ठाता मपञ्चकसेवकः ब्रह्मचारी इत्युच्यते औष्ठ्यान्त्य तृतया सेवी ब्रह्मचारी स उच्यते औष्ठ्यान्त पफ बभ म औष्ठ्यान्तं पकारस्य अन्तिमे मकारः तो तृतीयः म पंचकस्य सेवी यद्वा म तृतीयस्य सेवी ब्रह्मचारी उच्यते अस्य अग्रे वक्ष्यति न मांसभक्षणे दोषो न मध्ये न च मैथुने प्रवृत्तिरेषा भूतानां निवृत्तिस्तु महाफला एतेषां ब्रह्मचर्यं कुलमार्गे ब्रह्मचारिणः दिवि एव भवन्ति रात्रौ एतेषां कृते नग्नचर्या विधीयते रात्रौ नग्नचर्या कुलाचारे एभ्यः मपञ्चकं सेव्यते दिवि इमे ब्रह्मचारिवत् तिष्ठन्ति यावत् सूर्यम् अस्तमेति तावत् इमे ब्रह्मचारिणः अस्तमिते सूर्ये इमे साधारणा भवन्ति अव्यक्तप्रक्रियायां ननु न मांसभक्षणे दोषो न मध्ये न च मैथुने प्रवृत्तिरेषा भूतानां निवृत्तिस्तु महाफला इति मानव वचनम् अत्र उदाहृतं तो एतेषां प्रवृत्तिरेव तावत् जनानां स्वभावतः अपि मपञ्चके मत्रितये मकारत्रितय इति कौलिकानां मकारत्रितयं भवति येभ्यः मुद्रा और किं मीनं मुद्रा इति एभ्यः न स्वीकृतम् द्वयं मध्यमांसं तृतीयं मध्यमांस और यत् अस्माकं मते पंचमेन संतोष्य द्वितीयं पंचमेन संतोष्य विसृजेत् इति विधानं वर्तते तदत्र नास्ति इत्यादि युक्त्या मांसादि निवृत्तौ शास्त्रं प्रयोजकं न तत्प्रवृत्तौ तस्याः स्वारसिकत्वात् ये अनेन शंका क्रियते वादिना कि मांसादि निवृत्तो निवृत्तिस्तु महाफला इति उक्त्वा इति उक्त्या इति मनुवचनात् तस्मात् मपञ्चकं मत्रितयेभ्यः निवर्तनम् एव तावत् प्रयोजनं भवति तत्प्रवृत्तौ तस्मिन् प्रवर्तयितुं शास्त्रस्य प्रयोजनं न भवति कथं न भवति स्वारस्यकत्वात्
प्रवृत्तिरेषै भूतानां जनाः शास्त्राज्ञां विनापि यस्मिन् यत्र प्रवृत्ताः तत्र शास्त्राज्ञया शास्त्रवचनेभ्यः प्रवर्तनं तु निरर्थकं तस्य किं प्रयोजनं न हि मलिनः स्नायात् बुभुक्षितो वष्णीयात् इत्यादौ क्वचित् शास्त्रम् उपयुक्तम् शास्त्रे मलिन स्नायाद भूक्षित अश्नीयाद मलिनस्य स्वभावतः निसर्गतः एव स्नानादो और बुभुक्षितस्य भोजनादो प्रवृत्तिः दृश्यते तत्र शास्त्रस्य चोदना तत्र निरर्थकं भविष्यति तत्किमेतदुक्तं मित्याशंक्य आह तद्वर्जिता ये पशवः आनन्दपरिवर्जिताः आनन्दकृत्रिमाहारा तद्वर्ज्यं चक्रयाजकाः ये एतावता ये सर्वेषां कृते सर्वजनीनानां कृते नास्ति ये विशेषतया दीक्षिताः भवन्ति तेषां कृते एवं विधीयते ये केचन कुलप्रक्रियाम् अनुप्रविष्टा अपि तत्र विहितम् अपि एतत् लोभेन विचिकित्सया वा चक्रयागादो स्वस्मै परस्मै वा न ददति ते पशवः अत्र पशुत्वं किं ये अत्र दीक्षिता सन्तः चक्रयाजकाः अपि ये तत्र तत्र स्थिताः ते आनंद कृत्रिमाहारा अर्थात ते आनंद विषये भ्रांताः सन्ति सिद्धान्तं नानुसरन्ति तेषाम् अत्र पशुतुल्यत्वं पशवः इति संज्ञा भवति ते आनन्दवर्जिताः ते यथा वैष्णवेषु उच्यते अति दीन मलिन दुखी नितहि जिनके पद पंकज प्रेम नहीं इत्यादिवत् कौलिकेषु अपि ये कुलविधिं नानुसरन्ति ते निरानन्दाः भवन्ति खेदखिन्नाः दुःखिनः खेद दुःखदुःखिनः तिष्ठन्ति तद्वर्जं चक्रयाजकाः द्वयेऽपि निरये यान्ति रौरवे भीषणेत्विति द्वयेऽपि ये तत्र परस्मै स्वस्मै परस्मै स्वयं च ये अनानन्दिनः आनन्दपूर्वकं न तिष्ठन्ति अन्यस्मै अपि आनन्द हेतुषु सत्सु अपि ये अन्यान् अन्येषाम् आनन्दाय न भवन्ति ते पशवः ते तेषां किं भवन्ति पशव एव यतः परब्रह्मात्मभूतेन तदुद्भूतेन आनन्देन परिवर्जिताः पशूनां यत् ये आनन्दं न भवति पशवः परब्रह्मात्मभूतेन परब्रह्मात्मभूतः और ब्रह्मानन्दे ये ब्रह्मानन्दे विषयानन्दः इत्यस्य अत्र प्रकरणं चलति देहाद अवयव गृहीतात्माभिमान ते देहाभिमानिनः सन्ति तेषां देह व्यतिरिक्ते प्राणे मनोमये और विज्ञानमये आनंदमये तेषां गतिरेव न भवति अतएव देहाभिमान अविनिविष्टा पशवः पशुतुल्याः ते सन्ति द्वयेऽपि निरये यान्ति द्वये अर्थात् मद्वये मांस और द्वये सति अपि ते तेषां निरयगमनं भवति रौरवे भीषणे इति रौरवे भीषणे नरके तेषां निपातः भवति कुलाम्नायेषु ये सक्ता एभिर्द्रव्यैर्बहिष्कृता पशवस्ते समुद्दिष्टा नतैस्तु सहवर्तनम् ये कौलिकानां कृते विधिर्वर्तते ये कुलाम्नाये प्रसक्ताः किन्तु ये कुलाम्नाये न प्रसक्ता येषां कौलिकी दीक्षा नास्ति अर्थात् समयाचारिणः मिश्राचारिणः तान् विहाय ये कुलाम्नाये प्रसक्ताः किन्तु ये मद्वये मत्रये इत्यादिषु ये बहिष्कृताः ते पशवः समुद्दिष्टा ते पशुतुल्याः सन्ति तेषु न व्यवहरेत् इति कश्चित् आगमवाक्यम् अत्र उदाहृतम् ये भी स्वयं गर्धवशात् आनंद त्रीन् इमान् आहरन्ति मकारत्रयम् उपभुञ्जते चक्रं पुनर्लोभादिना तद्वर्जं यजन्ति तेऽपि पशवः इमे एव पशवः न ये कुलमार्गे दीक्षिताः सन्तः अपि ये मद्वयं मत्रयं न सेवन्ते ते पशवः त एव पशवः न सन्ति किन्तु ये गर्धवशात् गृधो अभिकांक्षायां ये अभिकांक्षावशात् लोभादेवशात् यद्वा आनन्दकृतः त्रीन् इमान् न आहरन्ति मत्रयं
एतान् न आहरन्ति मकारत्रयम् उपभुञ्जते चक्रं पुनर्लोभादिना, और ये केवलं लोभवशात् एव चक्रं चक्रे सम्मिलिता गुरुचक्रे यत् पुरा चक्रस्य यादृशं विवरणं तत्र सारादौ अस्माभिः अधीतं तत्र सम्मिलिताः भवन्ति, तेऽपि पशवः पशव एव इति प्राचीन सम्बन्धः। न केवलम् इमे एव मत्त्रयं मत्रये बहिष्कृता पशवः, किन्तु ये लोभादिवशात् तत्र सम्मिलिताः तेऽपि पशवः। विना गुरुं विना देवं मूढत्व परमेश्वरी मध्यमांसाशिनो नित्यं पशवे पशवस्तेन संशयः। गुरुं विना, देवता इष्ट देवं विना और मूढ़वत् ये शास्त्र कुलशास्त्रे अनभिज्ञाः ये मद्यं मश्नन्ति मांसं मश्नन्ति ते नित्य पशवाः, तेषां कृते निषेधः। नात्मेच्छया मपञ्चकम् उरीकुर्यात् इति कुलसूत्रकारः। एवं द्वयेऽपि ते विहितश्च अकरणादिति विहितस्य च करणात् भीषणे रौरवे निरके यान्ति तत्र यातना सहस्राणि अनुभवन्ति इत्यर्थः। एवं विहितेऽपि मद्वये विहितं यद्विहितं मद्वयं तस्य अस्वीकरणात् और यत् न विहितं तस्य स्वीकरणात् तत्तेषां ये पातकं भवति तेन ते निरयं यान्ति, रौरवं नरकं यान्ति, तत्र बहु यातना सहस्राणि अनुभवन्ति इत्यर्थः। वद कदाचित् स्यात् ये मद्यं मानववचनात् ये एक वर्ष पर्यन्तं मांसं न श्नन्ति ते स्वर्गभाग ते स्वर्गे ते अनंत पर्यन्तम् अनन्तकाल पर्यन्तं स्वर्गे निवसन्ति केवलं मांसस्य परित्यागात्। अत्र विपरीतं कथं प्रोक्तं? तो यस्मिन् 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 स्वे स्वेधिकारे या निष्ठा सगुणः परिकीर्तते। अत्र मपञ्चकस्य सेवने यत्र सौत्रामणि यागे और यद्वा वामदेवस्य उपासकेन द्वितीयागः अवश्यमेव करणीयम्। वामदेव कश्चित् शिवस्य उपासना भवति, तत्र द्वितीयागः स्त्रीप्रसङ्गः विधीयते। सौत्रामणि यज्ञे यथा सुरापानं विधीयते तद्वदिहापि योजनीयम्। सौत्रामणि यज्ञे सुरापानादिवत् ये तत्र न कुर्वन्ति अहंकारवशात् शास्त्राज्ञाम् उल्लङ्घयन्ति तेषां विहितस्य करणम् अविहितस्य अकरणम् इत्यादि अविहितस्य करणं विहितस्य अकरणम् इति पाप्मना ते निरयं यान्ति, नरके च सहस्राणि यातनान् अनुभवन्ति। किन्तु कुलमार्गे प्रविष्टा ये कुलमार्गे येषां दीक्षा नास्ति तेषां कृते विपरीतं स्यात्। स्वेस्वेधिकारे या निष्ठा सगुणः परिकीर्तितः। यदि कश्चित् ब्रह्मचारी सन् शिखासूत्रं विहाय और अद्वैतवादम् आश्रयेत स नारकी भविष्यति। गृहस्थस्य गृहत्यागः व्रतत्यागं वटोरपि भिक्षोरिन्द्रिय वनस्थग्राम सेवनं भिक्षोरिन्द्रियलौल्यं च वनस्थग्राम सेवनम् आश्रमापसदा एतेषां कृते यद् विहितं तदेतेषां कृते येषां कृते यद् न विहितं एतेषां कृते न विहितम्। अन्यस्य धर्मः अन्यः आचरेत् तस्य धर्मः कश्चित् अन्यः आचरेत् चेत् तेन विहितस्य करणम् अविहितस्य करणम् इत्यादि इति पाप्मना तस्य स नरकी भवति, नरकं प्रयाति। एवमेतत् कुलमार्गानुप्रविष्टेन सर्वदा स्वात्मानंद व्यंजकता मात्र परतया सेव्यम न तो तदगर्धेन। तो कथम अस्य सेवनं क्रियते? यत् आनंद रूप परब्रह्म स्वात्म आत्मनः एव ये कणिकां स एव सच्चंदन वनितादि रूपेण तस्यैव आनन्दस्य स एव आनन्दः अभिव्यञ्जते इति बुद्ध्या मपञ्चकस्य मत्रयस्य सेवनं विधीयते, न तु गर्धेन। गर्धेन लोभवशात् यद्वा केवलं कामना इत्यादि वशात् इंद्रिय लोलुपतया
लम्पटतया वा स्त्रीसेवनं तत्तु सर्वत्र गर्हितम् एव। तथा त्वेहि अस्य लौकिकेभ्यः को विशेषः स्यात् पंचकम सर्वो जन सेवते सर्वे मांसम कह न अश्नाति स्त्री प्रसंगः कह गृहस्थः न करोति। तथा त्वेहि अस्य लौकिकेभ्यः को विशेषः यदाहो ब्रह्मण्यानन्दाख्यं रूपं मतो यत्समाश्रयवशेन लभ्यत एव तदखिलं समाहरेत विषयगर्धनिर्मुक्तः कामात् मोहात् विषयाद् व्यतिरिक्ता भावसम्रूढात् प्रसरति आनन्दो यः सोऽपि पशूनामपि इह साधारः। एतावता तु सामान्यम्। यत् आनन्दादिषु प्रवृत्तिः तत् हेतुषु पशूनां मनुष्याणां तत्र सामान्यमेव। प्रसरति आनन्दो यः सोऽपि पशूनामपि यः साधारः चिन्मात्रात्मपरत्वे संवित्तेर्व्यञ्जको हि यो विषयः। तत्र चिन्मात्रात्मपरत्वे चिन्मात्र एव आत्मनः चिन्मात्रस्य आत्मनः संवित्तेः संवितशक्तिर्यः विषयानन्दे अभिव्यक्तिर्भवति अभिव्यञ्जते विषयानन्दे योग्यात्मना विभाति च भोक्तुः एवं सभुञ्जानो न लिप्यते इत्यादिवत् योग्यात्मना विभाति च भोक्तुः स्वात्मन्यन्यभेदतः सततम् उक्तः स एव विषयो भिन्नश्चा भेदितां समायातः। तो अन्येभ्यः पशुवादिभ्यः लौकिकेभ्यः दीक्षित विशेषस्य मपञ्चकं मत्रय सेवनम् अयमेव इत्थमेव भिन्नम्। अपरिच्युतस्वरूपैका अपृथग्भूतापि विषयसंवित्तिः भुज्यत एव त एते वीरव्रतिनो महाक्रमारूढाः। लक्षस्थो जपरूढ़ो नियमरतो ब्रह्मचर्यशान्तवनाः संघट्टेऽपि च रूढ़ो महामनस्वी सुशान्तवपुः। अपरिच्युतस्वरूपैरपृथग्भूतानि विषयसंवित्तिः। अपरिच्युत स्वरूपात् अप्रच्युतः नित्य सततोदितत्वात् और अपृथग्भूतापि विषयसंवित्तिः। विषयसंवित्तिः यत् सृक्चन्दन वनितादि विषयेन्द्रिय सन्निकर्ष जन्य सौख्येषु सत्स्वपि सभुञ्जानो न लिप्यते। सकल करणैः विषयान् भुञ्जानोऽपि कंचित कालं सर्ववृत्ति विसर्जनेन कंचित कालं अवस्थानं परापूजा इति अर्थसंदर्भपरो यं ग्रन्थः इति लिखति वरिवस्यारस्य चाकारः नित्याषोडशकार्णवस्य परापूजा इति प्रकरणे। नित्याषोडशकार्णवः अस्माभिः अनेन सहैव एनं किंचित परिसमाप्य नित्याषोडशकार्णवः समारभिष्यामः। अपरिच्युत स्वरूपैरपृथग्भूतापि विषयसंवित्तिः भुज्यते एव त एते वीरव्रतिनो महाक्रमा। वीरव्रतिनः महाक्रमारूढाः ये विषयान् ये न बिभ्यन्ति। भुञ्जानः स भुञ्जानो न लिप्यते। लक्षस्थो जपरूढ़ो लक्षस्थः ये लक्ष इति पुरा एक त्रिः पंच सप्त एकादश इत्यादि रीत्या यः लक्षः प्रोक्तं। जपश्चात्र यत् जपः प्रोक्तं। जपः नियमरतः नियमाः ब्रह्मचारी ब्रह्मचर्यम् अत्र यत् प्रोक्तं ब्रह्मचर्यम् ईदृशमेव। आनंदो परम ब्रह्म तत्र देहे तच्च देहे त्रिधा स्थितम्। त्रिधा स्थितम् त्रिधा अत्र अस्य अर्थः जयटेन जयर्थेन मद्य मांस मैथुनम् इत्येव कृतम्। मद्य मांस मैथुन इति रीत्या ब्रह्मचारी तत्र ते देहे त्रिधा स्थितम् इति देहे इति पदे विसंगति समायाति। आनंदो ब्रह्म परमं तत्र आनंदमयस्य स्वात्मानन्दः विषयान् ब्रह्मानन्दः स्वात्मा ब्रह्मानन्दः अन्यत् किं भवन्ति ब्रह्मानन्दः योगानन्दः विषयानन्दः एवं त्रिधा शरीरे आनन्दस्य त्रिधा शरीरे अव्यञ्ज्य। यद्वा कारणावस्थाया आनन्दः तस्यैव तैजस प्राज्ञ इत्यादि रीत्या देहे त्रिधा स्थितिः भवति आनन्दस्य। आनंद आकाश इत्यस्य तत् उपकारी द्वयं तत्र मद्वयम् उपकारी एवं फलं
अन्यत् तदात्मकम् अस्य ब्रह्मचर्ये स्थितिः ईदृशी ओष्ठ्यान्त्य तृतया सीवि औष्ठ्यान्त तृतया सीवि ओष्ठान्त पवर्गस्य अन्ते मकारः तत्तृतयं मकार तृतया सीवि ब्रह्मचारी स उच्यते। यथा ब्रह्मचारी नाम गृहस्थस्य अपि यः दिवाकर जी जी स्वामी यः चरण। गृहस्थः गृहस्थः एक पक्षपर्यन्तं जी 15 दिनपर्यन्तं यः गृहस्थः सन्नपि यः एक पक्षपर्यन्तं व्यवायादिषु व्यवायकर्मसु गृहस्थधर्मे धर्मात् विरतः भवति तस्यापि जी प्राजापत्य ब्रह्मचारी इति संज्ञा भवति। जी जी तो तद्वद् इहापि ये कुलमार्गे दीक्षितस्य मोपञ्चकादि सेवकस्य अपि ब्रह्मचारी इत्येव संज्ञा भवति। जी अतिमार्ग विनय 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 कथितैः समयाधर्मैषु संग्रहो यस्य योऽपि महासम्बुद्धः संविदमय एव सर्वदा स्वस्थः महामनस्वी सुशांत वपु एवं ये कर्णेन्द्रियैः सकल विषयान् भञ्जानः अपि आत्मनिष्ठः आत्मनः शिवा विना भावं यः विमृशति सः महासम्बुद्धः संविनमयः सर्वदा स्वस्थः स्वस्मिन् स्थितः विश्रान्तिं प्राप्तः स्वात्मानुभूतिसिद्ध्यै विषयस्पर्शी न लौल्यभावनया तदनन्तरं तस्य विषयादिषु यः स्पर्शः भवति तत् लौल्यवशात् न भवति किन्तु प्रारब्धवशात् उपस्थितः विषयः इत्येव भवति। स्वात्मानुभूतिसिद्ध्यै विषयस्पर्शी न लौल्यभावनया पशुभावना विमुक्तः स यवियुक्तो महामार्गे स एव तस्य पशुभावनया विमुक्तः स वीराचारे मत्रयं सेवकस्य बहुमाहात्म्यं वर्तते तस्यैव अत्र प्रशस्ति क्रियते। किन्तु लौल्यभावेन विषयलौल्यतया सः साधारण ये स्त्रैणः लम्पटः इत्यादिवत् योषितादिषु न प्रसक्तः और सः केवलं कलहाय यद्वा पशुपानाय मद्यसेवनं न करोति। स्वादाय इंद्रिय लौल्याय सा मांसादीनि न सेवते केवलं तत्र अंगत्वेन गुरुणा यथा नियुक्तः तथा करोति। यह सावधान वृत्तिः स्वात्मनि मध्येपि लोकयात्रायां वामाचार विधौ विभवत्यसौ पालने सदा अस्खलितः वामाचार विधौ अपि असौ पालनादौ सदा अस्खलितः तो लोकयात्रायां तस्य क्वापि व्यवधानं न भवति स सदैव यथावत् आचरति। कुलार्णवेऽपि लिखितं यां मैरेयं मदिरां पीत्वा देवापि मुमुह्यमानाः तां सेव्य कौलिकः एकाग्रचित्तः ध्यान आत्मविमर्शं करोति इति तस्य बहुमाहात्म्यं कौलिकस्य कुलार्णवतन्त्रे एवं लिखितम्। अत्रापि वामाचार विधौ अपि भवत्यसौ पालने सदा स्खलितः यश्चरम धातु सर्गे समयलवस्य अंतरे स्वसंवृत्या सर्वासां वृत्तीनां प्रस्त्यत्तमना चेतसो झटिति। ये चरम धातु विसर्ग स्थानम अस्य चिदगगन चंद्र अस्य शिवदृष्टि इत्यस्य यदि ज्ञानेच्छा क्रिया इत्यादीनां ऐकलौल्यं भवति तो एतासु अवस्थासु चरम धातु विसर्गे और अपरः भयदर्शने द्रुतपाठादि तत्र महाभये तत्र ज्ञानेच्छा क्रियादीनाम् ऐकलौल्यं हृदये भवति तो समयलवस्य अंतरे एकस्मिन्नेव क्षणे स्वसंवृत्त्या सर्वासां वृत्तीनां प्रत्यस्तमनाः चेतसो झटिति आनंद संविदुदयो रूपम तद ब्रह्मण समाख्यातम। ये कुल प्रक्रिया और आगमी की प्रक्रिया है। एनम अभिज्ञाय ये मध्यमांसादो प्रसक्ता ते तो वरा का पशव एव सन्ति ये तत्र ऐकलौल्यं यत्ते तेषां द्रुतपाठे भी भवति और महाभय अतिक्रुद्धः प्रहृष्टो वा किं करोमि इति वा मृशन् धावन् वा यत् पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः इत्यादि रीत्या उपायान् आश्रित्य ये स्वहृदये
आत्मनः परब्रह्मणः अविनाभावं ब्रह्मभावम् आत्मनः विमृष्टुम् एवं मपञ्चकम् अपि सेवते, तस्य बहु महात्म्यं वर्तते। तत्र लिखितं एकस्मिन् शास्त्रे योगवासिष्ठे भगवान् वसिष्ठाः दिवाकरजी सन्ति। जी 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 स्वामी अस्मि। स्वहस्ते खरपरं गृहीत्वा चाण्डालगृहे भिक्षां कृत्वापि यदि ब्रह्मज्ञानी भूयात् तच्च शोभनं ब्रह्मज्ञानम् आप्नुयात्, किन्तु यदि स्पर्शमात्रेण सम्पूर्णं पृथिवीं सुवर्णमयीं कर्तुम् अपि यस्य सामर्थ्यं स्यात् चेत् तर्हि अपि तादृशीं ब्रह्मज्ञानं विना अज्ञानम् आश्रित्य यदि ईदृशं सामर्थ्यं कस्यचित् भवेत् तर्हि तत् न समाश्रयणीयम्। एवं ये ब्रह्म एकान्ततः आत्मज्ञानम् आत्मनि अवस्थितिम् इच्छन्ति ते गुरुणा उपदिष्टमार्गेण गुरोः वचांसि विश्वस्य तैः ये कुर्वन्ति आत्मनिष्ठां सम्पादयन्ति अपि वामाचार अवलम्बनेन तेऽपि धन्याः, तेषामपि अत्र अस्मिन् शास्त्रे बहु प्रशस्तिः प्रोक्तम्। तन्त्रालोके मध्यमांससेवनं सुकरम् इति आसामेतत् इतरत्तु अमर्त्यानामपि दुष्करं किं पुनर्भोग्यभाजानां मर्त्यानां मध्यमपि शोभनं मद्यं मिलति एव, यदि न मिलति मद्यं कथं निर्मेयम् इति कुलार्णवतन्त्रे अस्य ये प्रोक्तं स्वरूपं रहस्यं। मांसस्यापि सेवनं सुकरं सर्वत्र मिलति एव, पुरा बलिपशु व्यतिरिक्तं मांसं न खादन्ति स्म सर्वे, कोऽपि जनः ब्राह्मणः वा क्षत्रियादयः अपि यः पशुः शस्यं विनाशयति, सल्लगी पल्लगी गोधा हरिण प्रभृतयः ते शस्यं खादन्ति विनाशयन्ति स्म, तान् भुक्त्वा खादन्ति स्म, तान् मारयित्वा खादयन्ति स्म क्षत्रियादयः। ब्राह्मणास्तु केवलं बलिपशुम् एव स्वीकुर्वन्ति स्म। तो अत्र लिखितं मांससेवनं सुकरं लोके। इतरत्तु नाम पंचमः स्त्रीप्रसङ्गः अमर्त्यानामपि दुष्करम्। अमर्त्यानां दुष्करं क्वचित् प्रोक्तं यत् किमस्ति भोग्यं भोजनशक्तिश्च, भोगः भोजनशक्तिः अत्र न भवति मर्त्यलोके। यदि भोगः उपलब्धं भोजनं तस्य शक्तिः नास्ति, यदि क्वचित् भोजनशक्तिः तत्र भोग्यं नास्ति, तो एवं स्वर्गे यद्यपि वर्तते यन्न दुःखेन संभिन्नं न च ग्रस्तम् अनन्तरम् एवं विधे भोगे सत्स्वपि ततः निपातः भवति न वा? निपातः भवति। तो निपाते सति तत्रापि किंचित् कत्वं कदाचित् कत्वं तो अस्ति एव। तो अनवरतं महाभोगः तत्र नास्ति, निरवधि महाभोगः स्वर्गेऽपि नास्ति, मर्त्यानामपि दुर्लभम्। तो तस्य अत्र का गतिः? तत्तु मध्यमांसादि व्यापारः सुलभं लोके, तृतीयः पंचम अस्माकं मते पंचमः तु मर्त्यानामपि दुर्लभं। तो तस्य सम्पादनं कथं स्यात् इत्यस्य प्रकरणं श्वः चलिष्यति। ओम कविगरजतवर्णं भवता ये प्राप्तं किं? प्राप्तं वरिवस्या रहस्यं। यतः अस्य शुभारम्भः वरिवस्या रहस्यं श्वः आरभ्यामः। ये बहु महत्वपूर्णं ग्रन्थः वर्तते। ये तन्त्रालोक इत्यादीनां तु काश्मीर व्यतिरिक्तेषु कौल मार्गावलम्बीषु एव तावत् अस्य प्रामाण्यं स्वीक्रियते, अन्यत्र अस्य प्रामाण्यं नास्ति। किन्तु नित्याषोडशीकारणवः प्रमाणभूतः ग्रन्थः आगमशास्त्रस्य। स्वतः आरविष्यामः। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। प्रणम्यन्ते। ओम अद्य भवतां वे मद्रासी सज्जनः न आगतः? न आगतः। केवी जी
सतीश जी।